ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तं तोटकं वार्तिककारमन्यान्नस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपारकरुणा सिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। मौनौ व्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् परिचेष्टान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। मौनं व्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् वसिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। वटविटपि समीपे भूमिभागे नषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि।
वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारभात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तुच्छिन्न संशयाः। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यस्तु छिन्न संशयाः। निधये सर्वविद्यानां दक्षिण दिशजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। निधये सर्वविद्यानां विषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोधूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। दक्षिणामूर्ति स्तोत्रस्य व्याख्या तत्त्वसुधा नाम व्याख्यानां चर्चां कुर्वन्तः स्म। अस्माभिः मन्दिरे द्रष्टुं शक्यते यत् सर्वे देवाः उत्तराभिमुखाः भवन्ति, किन्तु भगवान् महेश्वरः गुरुरूपेण शिष्याणाम् अज्ञानां निवारयितुं दक्षिणाभिमुखीकृत्य उपविशति।
ज्ञानप्रदाता सः शिष्याणां कृते उपदेष्टुं सः दक्षिणाभिमुखीकृत्य उपविशन्नस्ति। तस्य भगवतः स्तुतिरूपेण एतत् स्तोत्रं वर्तते, दक्षिणामूर्तिस्तोत्रम्। वयं प्रथमश्लोकस्य विवेचनं कृतवन्तः। दक्षिणामूर्तिस्तोत्रस्य व्याख्यायाः तस्याः नाम तत्त्वसुधा, तस्याः अध्ययनम् आरब्धवन्तः। एषा दक्षिणामूर्तिस्तोत्रस्य व्याख्या अत्र स्वयं प्रकाश इति वदति, सः एव व्याख्याकारः, तेन एव व्याख्या रचितं। सः वदति अत्र बालानां सुखबोधाय एषा व्याख्या कृता इति। अस्माभिः दृष्टं यत् आरम्भे व्याख्याकारः उक्तवान् यत् भगवान् शङ्कराचार्यः लोककल्याणार्थं मनुष्यशरीरं लब्धवान्, समस्त वेदांत दुग्ध समुद्रस्य मंथनं कृत्वा तर्क न्याय युक्तिभिः कृत्वा स्वर्णकलश स्तोत्रे अद्वैतामृतं प्रदत्तवान् इति। इति पूर्वं व्याख्याकारेण सम्यक् तत्र शङ्कराचार्यस्य स्तुतिमपि कृतवान्। आरम्भे आरम्भे कृतवान्। इदानीम् अस्य श्लोकस्य व्याख्यायां व्याख्याकारः उक्तवान् यत् इदं जगत् यद् वर्तते, बहिः वर्तते, तत् वास्तविकतया ज्ञातुः चेतसि एव प्रतिबिम्बरूपेण वर्तते। इदं जगत् विश्वं विविधप्रत्ययगम्यं, वेदादि सर्वविधं जगत् विविधप्रकारेण आकाशादि पञ्चमहाभूतात्मकं यत् दृश्यते तत् सर्वं वस्तुतः निजान्तर्गतम् आत्मनि एव दृश्यते। वस्तुतः आत्मनः बहिः नास्ति, ज्ञातुः अन्तः एव स्थितं भवति। यथा दर्पणे दृश्यमाना नगरी दर्पणात् बहिः नास्ति, सा तु दर्पणस्य अन्ते एव अस्ति। तथा एव इदं जगत् विश्वं विविधप्रत्ययगम्यम् इदं विश्वम् आत्मनः अन्ते एव वर्तते। दर्पणस्य अभावे नगरी न दृश्यते, तथा आत्म चैतन्यं विना जगतः प्रतीतिः न संभवति। अतः दृश्यमाननगरी, दर्पणदृश्यमाननगरी इदं विश्वं दृश्यमाननगरी तुल्यम् इति समानम्। यथा स्वच्छे दर्पणे महती नगरी प्रतिबिम्बिता दृश्यते, तथा एव आत्मनि इदं विश्वं भासते। सा नगरी कीदृशी नगरी? अत्र व्याख्या
कारेण उक्तं यत् तत्र तस्यां नगर्यां 14 भवनानि सन्ति। 7 वाप्यः सन्ति। विविधानि उपवनानि अपि सन्ति तत्र। दक्षिण उत्तर इति मनोहर मार्गद्वय विभूषिता अस्ति। मंगलदीपिका द्वय विराजिता। मंगलदीपिका द्वयम् इत्युक्ते सूर्यचन्द्र चन्द्रमा चन्द्राभ्यां प्रकाशिता अस्ति नगरी। अनेक क्रीडा शिकारी युक्ता। नानाविध जनसंकुला। क्वचित् घट्टमार्ग प्रदेशयुता च तत् तुल्यं समानम् इति। तदेव अन्तिमवाक्यम् अस्माभिः पठितम्। इदानीं तदुक्तम् इति आरभ्य पठनीयम्। पठामः। तदुक्तं भारती तीर्थैः तदुक्तं भारतीतीर्थैः निश्चिद्रदर्पणे भाति वस्तुगर्भं बृहज्जगत्। निश्चिद्रदर्पणे भाति वस्तुगर्भं बृहज्जगत्। सच्चित्सुखे तथा नाना जगद्गर्भमिदं वियत्। सच्चित्सुखे तथा नाना जगद्गर्भमिदं वियत् इति। वासिष्ठेऽपि वासिष्ठेऽपि वासिष्ठे इत्युक्ते योगवासिष्ठे। शिलोपाख्याने इदम् उक्तम्। शिलोपाख्याने इदम् उक्तम्। द्यौः क्षमा वायु वायुरथाकाशः पर्वताः सरितो दिशः। द्यौः क्षमा क्षमा मतलब क्षमा क्षमा द्यौः क्षमा आकाश पर्वताः दिशः। द्यौः क्षमा द्यौः क्षमा वायुरथाकाशः पर्वताः सरितो दिशः इति पठितव्यम्। सन्ति तस्यां शिला सा च सुशिरा नमनागपि। सन्ति तस्यां शिला सा च सुशिरा नमनागपि। अधिष्ठान अध्यारोप प्रक्रिया या प्रक्रिया अस्ति तत् अत्र अस्मिन् श्लोके दृष्टान्तसहितम् उक्तम् अस्ति। अतः व्याख्याकारः अस्य श्लोकस्य प्रथमश्लोकः भारतीतीर्थैः इत्युक्ते तत्र एषः श्लोकः पञ्चदश्यां दृश्यते। द्वितीयश्लोकः योगवासिष्ठे। भारतीतीर्थस्वामिनाम् इति पञ्चदशीकारः योगवासिष्ठः। तत्र शिलोपाख्यानमस्ति। तत्र शिलोपाख्यानस्य वचनानि अत्र आचार्यः व्याख्याकारः उद्धृतानि सन्ति। यानि वाक्यानि तत्र उक्तानि। इदानीं भारतीतीर्थानां श्लोकं पश्यतु। निश्चिद्रदर्पणे भाति वस्तुगर्भं बृहत् जगत्। निश्चिद्रम् इत्युक्ते छिद्ररहित। निश्चिद्रः छिद्ररहितः इत्युक्ते स्वच्छः दर्पणः इत्यर्थः। स्वच्छः दर्पणः स्वच्छः
निर्गतं छिद्रः निर्गतं छिद्रं यस्मात् सः निश्छिद्रः तादृशे दर्पणे निश्छिद्र दर्पणे भाति शोभते दृश्यते वस्तुगर्भं बृहत् जगत् किम् इदं जगत् बृहत् जगत् ईदृशं जगत् विशालं जगत् विश्वं वस्तुगर्भम् इदं जगत् वस्तुगर्भं वस्तुनि पदार्थाः गर्भे वस्तूनि गर्भे यस्य तत् गर्भ इत्युक्ते अन्ते अन्तरे वस्तूनि वस्तूनि इत्युक्ते पदार्थाः ये पदार्थाः जगति दृश्यन्ते वस्तूनि बहूनि वस्तूनि तथा वस्तुगर्भं वस्तूनि गर्भे यस्य तत् जगतः अन्ते वस्तूनि दृश्यन्ते बृहज्जगत् वस्तुगर्भम् इति विशेषणरूपेण वर्तते अत्र निश्चिद्रदर्पणे वस्तुगर्भं बृहज्जगत् भाति दृश्यते प्रकाशते यथा तद्वत् तथा यथा तद्वदेव तद्वदेव नाना जगद्गर्भं विविध नाना विविध जगद्गर्भं इदं जगत् विविधगर्भम् इदं जगत् वियत् आकाशादि आकाश आकाशादि आकाश प्रभृति जगत् इदं जगत् तथा एव सच्चित् सुखे सच्चित् सुख स्वरूपे ब्रह्मणि आत्मनि भाति यथा एकस्मिन् अखण्डे स्वच्छे दर्पणे बृहज्जगत् विशालं जगत् जगति पर्वतः वृक्षाः पर्वताः वृक्षाः नद्याः समुद्राः सन्ति विशालं जगत् दर्पणे स्वच्छे निश्चिद्रे दर्पणे यथा यथा प्रतिबिम्बितं सत् दृश्यते भाति तथा एव सच्चिदानंद स्वरूपे आत्मनि परमात्मनि आकाशवायु पृथिव्यात्मकम् इदं जगत् भासते आत्मा दर्पणवत् स्वच्छः निर्विकारः जगत् तत्र भासमानं प्रतिबिम्बितमात्रं भवति भासमानं भाति इति अस्य श्लोकस्य अर्थः पञ्चदश्यां दृश्यते यत् दक्षिणामूर्ति स्तोत्रे दृष्टान्तेन उक्तं तदेव अत्रापि अस्मिन् श्लोके अपि उक्तम् द्वितीयश्लोके तत्र योगवासिष्ठस्य शिलोपाख्यानस्य द्यौः क्ष्मा वायुः अथ आकाशः पर्वताः सरितः दिशः द्यौः इत्युक्ते स्वर्गलोकः क्ष्मा इति आकारान्त शब्दः इत्युक्ते भूमि पृथिवी इत्यर्थः द्यौः क्ष्मा वायुः पवनः मारुतः अथ आकाशः पर्वताः तरितः इत्युक्ते नद्यः पर्वताः सरितः दिशः सर्वाः दिशः सन्ति तस्यां शिला सा च सुशिरा न मनागपि शिला इत्युक्ते किं शिला तस्यां शिला सा च सुशिरा. This shloka is from the Yoga Vasishta. There is Shilopakyanam. Shila ityukte stone. This Shila means stone. What stone it is? It is not an ordinary stone. Shila. The
in the Shila, the stone, is just not a stone. In that stone, the Shila, Jyogu, Kshma, Vayugu, Parvataha, Saritaha, Dishaha, all the directions, quarters, all this Santi, Tasyam, Santi, Shilayam, Santi are contained within that stone. And that stone is stone represents Brahma. But Brahma, which is Akhanda, Nirvikara, Satchit, Sukha, Brahma, Vijnana, Ghana, Rasa, Brahma, Tatra, all these are said to be within that, and that stone represents Brahma. All these are contained within that Brahma, the entire universe, vast universe. Therefore, it is not outside, it is with not outside of Chaitanyam, it is within Chaitanyam. Ataha Shila, Chetana Rupini Shila. Sa Shila Atyantam Ghana Nischidra Shila Shilayam Antarbhage Jyogu Ukshma Vayugu Akashaha Parvataha Saritaha Sampurnamidam Jagat Tatra Vidyate. Iti Tatra Uttam Asti Shilopakyan. That Shila alone, Shila is worshipped. It is not ordinary Shila. Shilayam Vishnu Aro Paha, and that becomes Pujitaha, it is worshipped. The entire Jagat is contained, is contained within that. And that is Chetana Rupi Shila. Chichila. Sa Tasyam Chinmayi Shilayam Sushira na Managapi. Sushira na Managapi. Managitikte Alpamapi Sushira Nasti. Sushira itikte Chidra Yukta. Free from any Chidra itikte Sushira itikte holes. Hollow means it is one whole mass. It is Ghana ityartaha. Jnana Ghanam. It is one mass of consciousness, Chaitanyam. That is what is, everything is. And that Shila represents that Brahma, Chaitanya. Tatra Managapi Sushira Nasti. Sushira is not there. Sushira Chidra Yukta Nasti Sa Shila ityartaha. Iti Yoga Vasishte Tatra Eshaha Shlokaha Drishyate. Vishnu Shila iti. Vishnu Shila Tatra Idam Sarvam Jagat Tatra Bhasate. Chetana Rupa Chidrupi Chetana Rupini Shilayam Idam Sarvat Drishyate Bhasate. Sa Tasyam Shilayam Sushira Managapi Alpampi na Nasti. It is Sushira iti, no Managapi, no Chidra Pragita, no flaws, no defects. It is Akandaha ityartha, Akhandaha Nirvikaraha iti. Dvitiya shlokaha api asti. Yoga Vasishtataha atra Acharyaha udrutavan. Let us read. Apyatyanta ghanangaya sunirandra kritherapi
घनाघाया सुनीरन्ध्राकृतेरपि विद्यतेऽन्तर्जगद्वृन्दं व्योम्नीव विततो निलः विद्यतेऽन्तर्जगद् What is it? ततो निलः विद्यतेऽन्तर्जगद्वृन्दं जगद्वृन्दं जगद्वृन्दं जगत्समूहम् इत्यर्थः विद्यतेऽन्तर्जगद्वृन्दं व्योम्नीव विततो निलः विद्यतेऽन्तर्जगद्वृन्दं योगीव विततो निलः सन्धि विच्छेदं कृत्वा घनाङ्गाया सुनीरन्ध्राकृतेरपि अपि अपि अत्यन्त घनाङ्गायाः सुनीरन्ध्राकृतेः अपि विद्यते पूर्वरूपसन्धि विद्यते अंतर तत्र अवग्रहः न दृश्यते विद्यते अन्तः जगद्वृन्दम् इदं जगत् समूहं जगद्वृन्दं व्योम्नि इव विततः अनिलः अत्यंत घनाङ्गायाः घन इति is one mass intranslatable घना is घना homogeneous ब्रह्म एव अस्ति अखण्डं ब्रह्म एव एकमेव द्वितीयम् अन्य वस्तु नास्ति अखण्डं घन अत्यन्तं घनम् अंगं यस्याः अंग अत्यन्तं घनम् अंगं यस्याः सा बहुव्रीहि अत्यन्तं घनम् so अत्यन्तं घनम् one atyanta one solid that is not solid not physically one akhandam is brahma tas akhandam brahma tasmin brahmani atyanta ganangayah that refers to the shariram of brahma ghana ityukte na tu brahmanah ganam not physical not weight chid ghana ityartah atyanta ghana ityukte chid ghana इत्युक्ते अखण्डं ब्रह्म तत्र अन्य वस्तु नास्ति द्वितीय वस्तु नास्ति अत्यंत घनाङ्गायाः घन अंग शरीरं ब्रह्म एव अस्ति तद् ब्रह्म शरीरं तत्र ब्रह्म शरीरे घनाङ्गायाः सुनीरन्ध्राकृतेः इत्युक्ते तत्र नीरन्ध्र इत्युक्ते रन्ध्र नीरन्ध्र तत्र छिद्रं नास्ति नीरन्ध्र नो छिद्र इत्युक्ते holes no cracks there is no hole there is no gap that is ghana chid ghana one pure chaitanyam यथा गंगा सागरं दृष्ट्वा वयं वदामः गंगा एव सर्वत्र जलम् एव जलात् अन्यत् किमपि तत्र नास्ति जलमयं तद्वत् ओन्ली दट् अलोन् अतः सुनीरन्ध्राकृते सुष्ठु नीरन्ध्र आकृतिः यस्याः सा
तु इत्युक्ते शोभना, नीरंध्र, नो chidram, no gap, no flaws. One hole, it doesn't have any flaws, no gap, no hollow. So the languages. तत्र वर्तते कृतेः विद्यते वर्तते what तदेव ब्रह्मशरीरं तस्मिन् ब्रह्मशरीरे इदं जगद्वृन्दम् अन्तर्जगद्वृन्दम् ब्रह्मणः अन्तः किमस्ति अन्तः अस्ति वा भाग्यः अस्ति वा तथापि जगत् अस्ति ब्रह्मणि एव contained jagat is contained within Brahma. Contained within Brahma, then what is outside Brahma? Brahmanah bagihi kimasti. Sarvatra sarvam Brahma eva. Not sarvatra sarvam Brahma eva. ईदृशस्य ब्रह्मणः बहिः अन्तः अस्ति वा नास्ति यत् इदं जगत् दृश्यते जगत् समूहं तत् ब्रह्म निजान्तर्गतम् अन्तर्गतम् अन्तर्भागे वर्तते जगत् इदं यथा दृष्टान्तं पश्यतु व्योम्नि आकाशे आकाशे इव विततः अनिलः विस्तृतः अनिलः वायुः यथा आकाशः नीरन्ध्रः इत्युक्ते आकाशे छिद्रः नास्ति आकाश doesn't have hole, doesn't have flaws, doesn't have any porous holes so that another element can get into it. One mass, one whole akashah दृष्टान्त यथा नीरन्ध्रे आकाशे वायुः सर्वत्र व्याप्तः अस्ति तथा एव ब्रह्मणः अत्यंत अखंड रस ब्रह्मणि इदं जगत् अन्तः तिष्ठति अन्तः so within quote so ब्रह्मणि यद्यपि ब्रह्मणि अवयवाः न सन्ति तथापि इदं जगत् तत्र कल्पितं सत् प्रतिभाति इदं जगत् ब्रह्मणि कल्पितं सत् प्रतिभाति ब्रह्मणि एव वर्तते ब्रह्मणि अवयवाः न सन्ति ब्रह्मणः अवयवाः न सन्ति अवयवः अस्ति चेत् बहिः अस्ति ब्रह्मणः बहिः ब्रह्मणः अन्ते अन्ते इति अत्र उक्तम् अस्ति अन्ते इत्युक्ते बहिः अस्ति बहिः अन्तः बहिः इति कदा भवति तदा एव भवति यथा ब्रह्मणः अवयवाः सन्ति अत्र ब्रह्मणि अवयवाः न सन्ति इदं जगत् तत्र कल्पितं सत् प्रतिभाति इट इज appears in the Brahma this jagat इत्युक्ते सर्वम् इदं ब्रह्म एव जगत् भासते appears दर्पण दृश्यमान नगरी इत्यर्थः अतः इत्युक्ते इदं जगत् मिथ्या जगति इदं जगत् मिथ्या दक्षिणामूर्ति स्तोत्रे आचार्येण दर्पण दृष्टान्तः उक्तः अत्र शिला दृष्टान्तम् उक्तः जगति विकाराः भवन्ति तत्तु ब्रह्मणि इत्युक्ते दर्पणे शिलायां यथा विकाराः न सन्ति ब्रह्मणि कोऽपि विकारः न भवति शिलायां विष्णुशिलायां तत्र पृथिवी आकाश वायु इति यद्यपि न सम्भवति दर्पणे अपि नगरी न भवति तथा एव ब्रह्मणि अपि जगत् वास्तविकतया नास्ति किन्तु प्रतिबिम्बितरूपेण दृश्यते भासते तदेव अर्थः
Nice shlokas, Acharya, quoting. The Vyomni iva vitato anilaha, beautiful drishtanta. As the Vayu pervades the entire, pervades the space. Space doesn't have any hall, any chidra. यथा व्योम्नि आकाश व्योम्नि वायुः विततः विस्तृतः तद्वत्. That also Drishtanta has got limitation, but it's good Drishtanta to present that this Jagat is contained within Brahma. At least in Vayu, in this Drishtanta, Vayuhu Panchabhutah, Pancha Ekam Panchabhuta Vayu Prithvi ite सर्वे सृष्टाः. वायुः अपि सृष्टः, आकाशः अपि सृष्टः. सृष्ट आकाशे वायुः तत्तु संभवति जगति. One padartha contain other padartha, but Brahma is not like that. There is no second padartha. Dvitiya vastu nasti. So Drishtanta is Drishtanta. Cannot project more than that. Now, the next step. Nanu Pratichaha Antare Antare Yadi Tada Vishvam Tishtati Yadi Sada Vishwam Tishtati Tarhi Ragadivat Ragadivadantareva Tya Shankyaha. Difficult to read. So splitting. Ragadivat Antara Iva Anubhuyeta Iti Ashankya Aha Atmani Ityadina Atmani Swaprakashe Pratichi Vishaye Ashraye Cha Yamaya Avidya Surye Pechakadinam Andhakara Pratitivat Pratitivat Sandhi Yaraha Runasiko Va Pratitivat Mamaham na janami iti Brahma Anubhava Siddha Taya Mayaya Bhagihi Swasmad Bhaghya Deshe Udbhutamibha Avirbhutamibha Pashyan Avalokayan Yaha iti Uttaratra Sambandhaha Nanu iti tatra akshepaha athava samshayaha. A doubt is raised. If this Jagat, if the Jagat is contained within the Pratyekatma, then the Jagat should be experienced as being inside, like Raga, Divat, Raga, Dvesha, Ityadi, Raga, Dvesha, Chinta,
Sukham, Dukkam, Ityadaya, Ityadivat. Should be experienced inside like Raga, Dvesha, etc. and other Ityadi, other emotions. If this Jagat is within the Pratyahatma, Nanu, Pratichaha Antare, inside, Pratichaha Pratyakatmani, Idam Jagat Pratyahantare, Pratyakatmani, Shamitam, Pratichaha Antare, Pratyakatmani, Vartate, we can supply Vartate, Edi, Sada, Targi, Tat, Edi Vishwam Tishtati, Pratichha Antare, Pratichontare, Sandhi, Pratyakatmani Antare, Idam Vishwam Tishtati, Edi, Tishtati, if. Targi, Ragadivat, Antare eva Anubhuyet, Ling, Anubhuyet, Ragadivat, Raga, Dvesha, Kama, Krodha, Sukha, Dukkha, Chinta, Sarve, Anubhavaha, Santi, Kila, Tadvat. Ante eva Anubhuyeta iti Ashankya, doubt can come. Ataha eva Acharyena, Tatra, Putra, Dakshinamurti Sloke, Acharyan Uktam Asti, Atmani. Atmani iti Uktam Shloke, Atmani. यदि जगतः यदि जगत अंतः अस्ति प्रत्यगात्मनि तर्हि रागादिवत् अंतः किमर्थं न भासते इति शंकां कृत्वा व्याख्याकारः उत्तरमपि वदति सूर्ये पेचकादीनाम् अंधकार प्रतीतिवत् सूर्ये पेचकादीनाम् अंधकार प्रतीतिवत् तो सूर्ये पेचक इत्युक्ते औल् आन्दै पेचक सूर्यः अस्ति किन्तु पेचकादीनाम् अंधकार प्रतीतिः अस्ति यद्यपि सूर्यः अस्ति आकाशे अहनि दृश्यते सूर्यः आकाशे तत्रापि पेचकादीनाम् अंधकार प्रतीतिः अस्ति प्रतीतिवत् स्वप्रकाशे प्रतीचि विषये आश्रये च माम् अहं न जानामि इति भ्रम अनुभव सिद्धा या माया विद्या अस्ति तया मायया यः स्वस्मात् बहिः इत्युक्ते भाग्यदेशे औट्सैड् उद्भूतमिव आविर्भूतमिव as though external idam vishwam pashyati pashyan avalokayan vartate pashyan drishyamana nagari yata prechaka iti ulukah ityartha ulukah aul yes another word ulukah prechakanam krite surya अंधकारः भासते यद्यपि सूर्यः अस्ति आकाशे तथापि अंधकार प्रतीतिः एव अस्ति प्रेक्षकादीनां कृते उलूकानाम् अन्यपक्षीणां मृगाणामपि तथा एव अस्माकम् आत्मनि अज्ञानं वर्तते यद्यपि सूर्यः अस्ति तथापि अंधकार प्रतीतिः अस्ति प्रेक्षकादीनां तथा अस्माकमपि आत्मनि अज्ञानं वर्तते तस्मात् अज्ञानात् अंतस्थितम् इदं जगत् कुत्र अस्ति अंतस्थितं प्रत्यगात्मनि स्थितं बहिः इव भासते यथा स्वप्ने as in the dream यथा स्वप्ने वयं पर्वतं पश्यामः नदीं पश्यामः समुद्र नगर
नगराणि सर्वं पश्यामः नगरे, किन्तु कुत्र अस्ति अस्माकं शरीरात् बहिः इव दृश्यन्ते, किन्तु अन्ते एव। तथा एव जागृत प्रपंचे अपि, यथा स्वप्ने तथा जागृत प्रपंचे, तदेव अर्थः। प्रत्येगात्मा which is chaitanyam, which is both the vishaya and ashraya. Vishaya, प्रत्येगात्मनि विषये आश्रये च, which is both the vishaya and also the ashraya of knowledge. प्रत्येगात्मनि विषये आश्रये च, which is the vishaya and it is a locus of maya, avidya. Avidya kutra asti? Avidya is not outside. Avidya also illumined by Chaitanya. Avidya is also illumined. Therefore, Pratichi Pratyekatmani Vishaye Ashrayecha. Maya as its Ashraya in Pratyekatma. I don't know that Ajnanam also as its Ashraya in the Chaitanyam. Chaitanyam which illumines the Ajnanam. So it is not something outside Ajnanam limits. Then it will result in Dvaitam. So Ajnanasya Ashrayaha Atma. Atma, which is the Vishaya as well as Ashraya of knowledge, which is the Ashraya of knowledge. There, Tatra Maya Asti, ignorance as its locus. Ignorance as its locus in Brahma, in Atma. Brahma Anubhava, Brahmena, because of Brahma, delusion. Similar to Pechakadina, Andhakara Pratitihi. Even though sun is there, but Pechaka perceives only darkness. Tadvat Mayaya idam jagat avirbhutam udbhutam avirbhutam iva. As though it is appears outside. Jagat brahmena bagihi iva bhasate. Yatha swapne tata jagat prapanche api. Tasmat bhagyadesha external, bhagye udbhutam iva avirbhutam iva. Yatha swapne तथा भाग्य जागृत प्रपंचे अपि स्वप्न प्रपंचः सुप्त पुरुषस्य कृते बहिः अस्ति। यदा सः पुरुषः जागृतः भवति तदानीं किं भवति? स्वप्नः नास्ति। अतः स्वप्नः अन्ते एव सुप्तपुरुषस्य अन्तस्तः बगिः इव यथा दृश्यते स्वप्ने तथा एव इदं जगत् विविध प्रत्ययगम्यम् इदं जगत् अपि भाग्ये स्वस्मात् भाग्यदेशे यथा स्वप्ने उद्भूतम् इति उद्भूतम् आविर्भूतम् इव पश्यति तद्वत् तथा स्वप्ने बगिः इव दृश्यते तद्वत् जागृत प्रपंचे अपि अवलोकयन् इति उत्तरत्र इट इज कनेक्टेड टू द फॉलोइंग द कनेक्शन इति उत्तरत्र संबंधः द कनेक्शन continues in the next part. So therefore it is ragadivat iti आशंक्य प्रश्नं पृष्टवता इति प्रश्नं पृष्टवान् पूर्वपक्षी अथवा विद्यार्थी कोऽपि तस्य उत्तरम् इदं जगत् अन्ते इति अन्ते एव प्रतीति तस्य प्रतीतिः अन्ते एव कथं रागादिवत् इति अन्ते एव तर्हि अनुभूयेते इति आशंक्य तस्य उत्तरम् उक्तम्
Brahmena Mayaya Bagigi Iva Bhati Idam Jagat. Therefore, Idam Jagat Kutra Asti. Idam Jagat Jagat Nasti. Jagat appears to be there, appears to be outside of you. It is all contained within you. Therefore, there is no Jagat. It is like Swapna. Like Swapna, there is no Jagat outside the dreamer. Similarly, the Bhagya Avastayam api. So therefore, Brahma Anubhava Siddha. It is Brahma. It is because of Ajnanam, delusion. Because of delusion, Pechakadina Mandakara Pratitivat, it is Bhagihi Udbhutam Iva, Brahma Anubhava Siddha. This is the answer. Yadi Jagat Antaha Tishtati Tarhi Raga Dveshadivat Antaha Kutaha na Anubhuyate iti Prachetasya Uttaram Pechakadinam Andakara Pratitihi Vat Idam Jagat Mayaya Brahma Anubhava Siddha Tasmat Bhagye Bhagihi Pratiyate Idam Jagat. That is the answer. So, due to Maya, therefore, Aham na janami, I do not know. Iti Maya kidrishi bhavati, Aham na janami, I don't know. Iti Ajnana Rupini Maya sa Mayayaha prabhavena idam jagat bhagihi drishyate outside. So, beautiful drishtanta. Surye pechakadinam andakara pratitihi yata tadvat. सूर्यप्रकाशः अस्ति सर्वत्र, किन्तु प्रेक्षकादीनां कृते अन्धकारः अस्ति, दृष्टिदोषः अन्धकारः कल्पयति. तथा एव आत्मनि जगत् नास्ति, किन्तु अविद्यया मायया जगत् बहिः अस्ति इव दृश्यते. अविद्यावशात् पुरुषः स्वस्मात् बहिः इदं जगत् पश्यन् अवलोकयन् सः भ्रमितः भवति. भ्रम परमार्थतः इदं जगत् कुत्र अस्ति दर्पणगरीवत् आत्मनः अन्ते एव विद्यते. Important thing to be understood. So therefore idam jagat bhagihi nasti. It is not outside. Antastitam maya antastitam vastu bhagihi iva bhasayati. It is projected as though it is external. It is internal. It is inside. Inside means inside within Pratyekatma. Pratyekatma is inside, and what is outside Pratyekatma? Everything is Pratyekatma. Atma Brahma. Brahmani eva antargatam. That's it, Nijantargatam. Interpretation of the word Nijantargatam to be understood clearly. Then the next line. Antarvidyamanasya jagataha Antarvidyamanasya jagatah bhagyattvena anubhave bhyatvena anubhave drishtantam aha drishtantam aha yata nidraya iti yatha nidraya iti yata nidraya swapnam jagat taditarupa swapnam sakshini swasmin adhyastataya swasmin adhyastataya sandhi Namutagama sandhi swasmin adhyastataya, the status of being adhyasta adhyastata pratipadikam adhyastataya stitamapi swasmat bhagihi
स्वस्मात् बहिः You should be able to read and split and then connect the words, do the Anvaya, understand. Sthitam iva स्थितम् स्थितमिव anubhavati अनुभवति tadvat. तद्वत् When we read like this, you understand the meaning, right? Some arthaspranam happens. Otherwise, it will be one full long look with something very difficult. Eva idham एव इदम् इदम् jagat prapancham api. जगत्प्रपञ्चम् अपि Idam jagat प्रपञ्च idam jagat. जाग्रत् Sorry, kshamyatam. Idam jagrat prapancham. Idam jagrat prapancham api. जाग्रत्प्रपञ्चम् अपि प्रपञ्चम् अपि Swasmin pratyak chaitanye स्वस्मिन् प्रत्यच्चैतन्ये adhyastataya sthitam eva अध्यस्ततया स्थितम् एव adhyastataya sthitam eva swa adhyasta dehadi sadhatmya adhyasavashat स्वाध्यस्थ देहादि sadhatmya adhyasavashat तदात्म्य अध्यासवशात् There is no adhyaya, adhyasa, tadatmya adhyasa. Tada adhyasa atasmin tadbuddhi adhyasaha. Tadatmya adhyasa. Taking that which is not like a shariram atma iti manyate tadatmyam adhyasa vashat swasmad bhagihi iva pashyati. स्वस्मात् बहिः इव पश्यति Anyatha अन्यथा jadasya jagataha जडस्य जगतः pratyak chaitanyena saha प्रत्यच्चैतन्येन सह संयोगादि अन्यतम संबंध संभवेन असंभवेन. Okay. Sambandha asambhavena. Sambandha asambhavena. Okay. Please read. संयोगाद्यन्त आद्यन्त संयोगादि अन्यतम संबंधा संबंधा संभवेन. असंभवेन संयोगादि अंत संयोगादि अन्यतम संयोगाद्यन्यतम not adi संयोगादि अन्यतम अन्यतम संबंध असंभवेन impossibility प्रतीचः सकाशात् जगत is बाणम जगत बाणम न स्यात् जगद्बाणं न स्यात् तस्मात् तत्र अध्यस्तमेव तत् तस्मात् तत्र अध्यस्तमेव तत् Okay. I think we will read this, find this in next class. This adhyasta is from here, the market. Okay. It requires some explanation. We will see. We'll stop here. These two shlokas are elaborately discussed in the Vyakhyanam. Important to understand. Okay, we will stop here. From here we will read next class. Om Purnamadav Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Hari Om Shri Gurubhyo Namaha Hari Om Dhanyavadah. धन्यवाद जी। धन्यवादः जी।